न सत्यं तेषु विद्यते असत्यमप्रतिष्ठन्ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं विमन्यतामहेतुकम् एतान् दृष्ट्वावष्टभ्य नष्टात्मानोपबुद्धया प्रवर्ते प्रकर्मणः क्षयाय जगतो हिताः कामाश्रित्य दुष्परगन्धं ममानामदान्विताः मोहाद्गृहीत्वा सद्ग्राहान् प्रवर्तन्ते शुभ्रताः चिन्तामपरिमेयान्ति प्रलयान्तामुपाश्रिताः कामोपभोगपरमा एतावदिति निश्चिताः आशापाशशतैर्बद्धाः कामक्रोधपरायणाः ईहते कामभोगार्थमन्यायेनाथ सञ्चयान् इदमद्य मया लब्धामिमं प्राप्स्ये मनोरथम् इदमस्ति इदमपि भविष्यति पुनर्धनम् असौ मया शत्रुर्हनिष्ये चापरानपि ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी आद्यो विजनवानस्मि पुण्योऽस्ति सदृशो मया यक्षे दास्यामि मोदिष्य यज्ञानविमोहिताः अनेकचित्तविभ्रान्ता मोहजालसमावृताः प्रसक्ता कामभोगेषु पतन्ति नरकेषु च आत्मसम्भाविता स्तब्धा धनमानमदान्विताः यजन्ते नाम यज्ञस्ते दम्भेनाविधिपूर्वकम् अहङ्कारं बलं दर्पं कामं क्रोधं च संश्रिताः मामात्मकर्मेषु प्रविशन्तो विदूयकाः तानहं विशदक्रूरान् संसारेषु नराधमान् शिवानजस्रमशुभानासुरीष्वेव योनिषु आसुरीयोनिमापन्ना मूढा जन्मनि जन्मनि मामप्राप्यैव कौन्तेय ततो यान्ते नागतिम् त्रिविधं नरकस्य द्वारणाशमात्मनः कामक्रोधस्तथा लोभस्तस्मादेतत्रयं त्यजेत् एतैः विमुक्तः कौन्तेय तमद्वारे स्त्रिभिर्नरः आचार्यात्मनश्चेय ततो याति परां गतिम् यः शास्त्रविधिमसृज्य वर्तते कामकारतः न स सिद्धमवाप्नोति न सुखं न परां गतिम् तस्मात् शास्त्रं प्रमाणन्ते कार्यकार्यो व्यवस्थितो ज्ञात्वा शास्त्रविधान् युक्तं कर्म कर्तुमिहार्हसि हरि ओं तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे दैवासुर सम्पदि विभागयोगो नाम षोडशोऽध्यायः। ओं श्रीकृष्णार्पणमस्तु। श्री गुरुचरणार्पणमस्तु। कृष्ण भगवान की जय। ओं श्री परमात्मने नमः। अथ सप्तदशोऽध्यायः। अर्जुन उवाच एषा श्रुतिमसृज्य वेदन्ते श्रद्धयान्विताः तेषानिष्ठा तु का कृष्ण सत्त्वमाहो रजस्तमः। श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु। सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत। श्रद्धामयोऽयं पुरुषो यो यच्छ्रद्धस्य एव सः। एजन्ते सात्विका देवान् यक्षरक्षांसि राजसाः प्रेतान् भूतान्यच्चान्ये यजन्ते तामसा जनाः। अशास्त्रविहितं घोरं तपयन्ते तपोजनाः दम्भाहङ्कारसंयुक्ता कामरागबलान्विताः वर्जयन्तः शरीरस्थं भूतग्राममचेतसा माञ्चैवान्तशरीरस्थं तान् विद्यासुरनिश्चयान् आयासपथस्य त्रियो भवति प्रियः यज्ञस्तपस्तादानं न्यासां वेदमिमं शृणु। आयुसत्त्वबलारोग्य सुखप्रीतिविवर्धनाः रस्या स्निग्धा स्थिरारुद्या आहारः सात्विकप्रियाः तत्त्वं ललवनात्युष्णातीक्ष्णरूक्षविधायिनः आहाराजयश्रेष्ठा दुःखशोकामयकराः यातयामकरसम्भूतिपरिषदञ्चयत् उद्दिष्टमक्षामेध्यं भोजनं तामसा प्रियम् अपराकाङ्क्षिर्यज्ञो विधिदृष्टो यैजते यष्टव्यमेवेति मनस्समाधाय स सात्विकः अभिसन्धाय तु फलं धर्मार्थमपि चैव यत् ईजते भरतश्रेष्ठ तैयज्ञो विद्धि राजसं विधिहीनं सृष्टानं मन्त्रहीनं दक्षिणं श्रद्धाविरहितं यज्ञं तामसं
सात्विकं परिचक्षते देवकी च गुरुप्राज्ञा पूजनं शौचमार्जवम् ब्रह्मचर्यमहिंसा च शारीरं तप उच्यते अनुदैवकरं वाक्यं सत्यं प्रियहितैः स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते मनप्रसादसौम्यत्वं मौनमात्मनिग्रहः भावसंशुद्धिरित्येतत् तपो मानसमुच्यते श्रद्धया परया तप्तं तपस्तत्त्रिविधं नरैः अपराकाङ्क्षी वियुक्तैः सात्विकं परिचक्षते सत्कर्मानुपूजार्थं तपोदम्भेन चैव यत् क्रियते तदीयं प्रोक्त राजसञ्चलमध्रुवम् मूढायेणात्मनो यत् क्रियया तस्योत्साधनार्थं तमसमुदाहृतं दातव्यमिति यद्दानं दीयतेऽनुपकारिणे देशकाले च पात्रे च तद्दानं सात्विकं स्मृतं यत्तु कृत्युपकारार्थं फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्ट तद्दानं राजसंस्मृतम् अदेशकाले च ज्ञानम् अपात्रेभ्यश्च दीयते असत्कृतमज्ञातं तत्तामसमुदाहृतम् ॐ तस्सदिति निर्देशो ब्राह्मणस्य स्मृतः ब्राह्मणस्तेन वेदाश्च यज्ञाश्च विहिता पुरा तस्मादोमित्युदाहृत्य यज्ञदानतपक्रियाः प्रवर्तन्ते विधानोक्ता सततं ब्रह्मवादिनां तदुचितनिसन्धाय फलं यज्ञतपक्रियाः दानक्रियाश्च विविधा क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च साहित्ये तत्प्रयुज्यते प्रशंसे कर्मणि तथा सत्यं पार्थयुज्यते यज्ञे तपसि दाने च स्थितिः सदति चोच्यते कर्म चैव तदर्थीयं सदित्येवाभिधीयते अस्य दया दत्तं तपस्तत्तं कृतं च यत् असदिति उच्यते पार्थ न च तत्प्रेत्यनो ह्यः हरि ओम् तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे श्रद्धात्रयभावयोगो नाम सप्तदशोऽध्यायः। ॐ श्रीकृष्णार्पणमस्तु। श्रीगुरुचरणार्पणमस्तु। गोपाल कृष्ण भगवान की जय। ॐ श्री